अथ चतुर्थः सर्गः। रामाभिषेणनम्। श्रुत्वा हनुमतो वाक्यं यथावदनुपूर्वशः ततो ब्रवीन्महातेजा रामः सत्यपराक्रमः। श्रुत्वा हनुमतो वाक्यं यथावदनुपूर्वशः ततो ब्रवीन्महातेजा रामः सत्यपराक्रमः। यान्निवेदयसे लङ्कां पुरीं भीमस्य रक्षसः क्षिप्रमेनां वथिष्यामि सत्यमेव ब्रवीमि ते। अस्मिन् मुहूर्ते सुग्रीव प्रयाणमभिरोचये युक्तो मुहूर्तो विजयः प्राप्तो मध्यं दिवाकरः। अस्मिन् मुहूर्ते विजये प्राप्ते मध्यं दिवाकरे सीतां हृत्वा तु मे यातो क्वासौ व्यास्यति यास्यतः। सीता श्रुत्वा वियानं मे आशामेष्यति जीविते जीवितान्ते मृतं स्पृष्ट्वा पीत्वा विषमिवातुरः। उत्तरा फल्गुनी ह्यद्य श्वस्तु हस्तेर्योक्ष्यते अभिप्रयाम सुग्रीव सर्वानीकसमावृताः। निमित्तानि च धन्यानि यानि प्रादुर्भवन्ति च निहत्य रावणं सीताम् आनयिष्यामि जानकीम्। उपरिष्टाद्दिनयनं स्फुरमाणमिदं मम विजयं समनुप्राप्तं शंसन्ति वा मनोरथम्। ततो वानरराजेन लक्ष्मणेन च पूजितः उवाच रामो धर्मात्मा पुनरप्यर्थकोविदः। अग्रे यातु बलस्यास्य नीलो मार्गमवेक्षितुं वृतः शतसहस्रेण वानराणां तरस्विनां फलमूलवता नीलां शीतकाननकारिणां पथा मधुमता चाशु सेनां सेनापतेनयां दूषयेयुर्दुरात्मानः पथि मूलफलोदकं राक्षसाः परिरक्षेथात् तेभ्यस्त्वं नित्यमुद्यतः। निम्नेषु गिरिदुर्गेषु वनेषु च वनौकसः अभिप्लुत्याभिपश्येयुः परेषां निहितं बलम्। यच्च पल्गो बलं किञ्चित् तदत्रैवोपयुज्यताम् एतद्विकृत्यं घोरन्नो विक्रमेण प्रयुध्यताम्। सागरौघनिभं भीममग्रानेकं महाबलाः कपिसिंहाः प्रकर्षन्तो शतशोथसहस्रशः। गजश्च गिरिसङ्काशो गवयश्च महाबलः गवाक्षश्चाग्रतो यान्तो वाहिन्या वानरर्षभाः। यातु वानरवाहिन्यां वानरः प्लवतां वरः पालयन् दक्षिणं पार्श्वं ऋषभो वानरर्षभः। गन्धहस्तीव दुर्दर्शस्तरस्वी गन्धमादनः यातु वानरवाहिन्याः सव्यं पार्श्वमधिष्ठितः। यास्यामि बलमध्येऽहं बलौघमभिवर्षयन् अधिरुह्य हनूमन्ता ऐरावतमिवेश्वरः। अङ्गदेनैष संयान्तो लक्ष्मणश्चान्तकोपमः सार्वभौमेन भूतेशो द्रविणाधिपतिर्यथा। जाम्बवाञ्च सुषेणश्च वेगदर्शी च वानरः ऋक्षराजो महासत्त्वः कुक्षिं रक्षन्तु ते त्रयः।
राघवस्य वचः श्रुत्वा सुग्रीवो वाहिनीपतिः व्याधिदेशमहावीर्यान् वानरान् वानरर्षभः ते वानरगणाः सर्वे समुत्पत्य युयोत्सवः गुहाभ्यक्षकरेभ्यश्च आशुपुप्लुभिरे तदा ततो वानरराजेन लक्ष्मणेन च पूजितः जगाम रामो धर्मात्मा ससैन्यो दक्षिणां दिशम् शतैः शतसहस्रैश्च कोटिभिरयुतैरपि वारणाभैश्च हरिभिर्ययो परिवृतस्तदा तं यान्तमनुयाति स्म महते हरिवाहिनी हृष्टाः प्रमुदिताः सर्वे सुग्रीवेणाभिपालिताः आप्लवन्तप्लवन्तश्च गर्जन्तश्च प्लवङ्गमोः क्वेलन्तो विनदन्तश्च जग्मुर्वै दक्षिणां दिशम् भक्षयन्तः सुगन्धीनि मधूनि च फलानि च उद्वहन्तो महावृक्षान् मञ्जरीपुञ्जधारिणः अन्योन्यं सहसा दृप्ता निर्वहन्ते क्षिपन्ति च पततश्चोत्पतन्त्यन्ये पातयन्त्यपरे परान् रावणो नो निहन्तव्यः सर्वे च रजनीचराः इति गर्जन्ति हरयो राघवस्य समीपतः पुरस्तादृशभो वीरो नीलः कुमुद एव च पन्थानं शोधयन्ति स्म वानरैः बहुभिर्वृताः मध्ये तु राजा सुग्रीवो रामो लक्ष्मण एव च बलिभिर्बहुभिः शूरैः वृताः शत्रुनिबर्हणैः हरिः शतबलिर्वीरः कोटिभिर्दशभिर्वृतः सर्वामेकोऽक्यवष्टभ्य ररक्ष हरिवाहिनीम् कोटिशतपरिवारः केसरी पनसो गजः अर्कश्चातिबलस्पार्श्वा एकं तस्याभिरक्षते सुषेणो जाम्बुवां चैव वृक्षैश्च बहुभिर्वृतौ सुग्रीवं पुरतः कृत्वा जघनं संरक्षतुः तेषां सेनापतिर्वीरो नीलो वानरपुङ्गवः सम्पतन् प्लवतां श्रेष्ठां तद्बलं पर्यपालयत् दरीमुखः प्रजङ्गश्च रम्भोतरभसः कपिः सर्वतश्च युयुर्वीरा त्वरयन्तः प्लवङ्गमान् एवं ते हरिशार्दूला गच्छन्तो बलदर्पिताः अपश्यंस्ते गिरिश्रेष्ठं सख्यं द्रुमलतायुतं सरांसि च सुपुल्लानि तटाकानि महान्ति च रामस्य शासनं ज्ञात्वा भीमकोपस्य भीतवत् वर्जयन्नगराभ्यासां तथा जनपदानपि सागरौघनिभं भीमं तद्वानरबलं महत् निःससर्पमहाघोषं भीमघोष इवार्णवः तस्य दाशरथेः पार्श्वे शूरास्ते कपिकुञ्जराः तूर्णमापुप्लुः सर्वे सदश्वा इव चोदिताः कपिभ्यां मुह्यमानौ तौ शुशुभाते नरर्षभौ महद्भ्यामिव संस्पृष्टौ ग्रहाभ्यां चन्द्रभास्करौ ततो वानरराजेन लक्ष्मणेन च पूजितः जगाम रामो धर्मात्मा ससैन्यो दक्षिणां दिशं तमङ्गदगतो रामं लक्ष्मणः शुभया गिरां
उवाच परिपूर्णार्थो वचनं प्रतिबाणवान् हृतामवाप्य वैदेहीं क्षिप्रं हत्वा च रावणम् समृद्धार्थः समृद्धार्थाम् अयोध्यां प्रति यास्यसि महान्ति च निमित्तानि दिवि भूमौ च राघवाम् शुभानि तव पश्यामि सर्वाण्येवार्थसिद्धये अनुवाति शुभो वायुः सेनां मृदुहितः सुखः पूर्णबल्गुस्पराश्चेमे प्रबदन्ते मृगद्विजोः प्रसन्नाश्च दिशः सर्वा विमलश्च दिवाकरः उशना च प्रसन्नार्चिरनुत्वं भार्गवो गतः ब्रह्मराशिर्विशुद्धश्च शुद्धाश्च परमर्षयः अर्चिष्मन्तः प्रकाशन्ते ध्रुवं सर्वे प्रदक्षिणम् त्रिशङ्कुर्विमलो भाति राजर्षेः सपुरोहितः पितामहः पुरोऽस्माकम् इक्ष्वाकूणां महात्मनां विमले च प्रकाशे ते विशाखे निरुपद्रवे नक्षत्रवरमस्माकम् इक्ष्वाकूणां महात्मनां नैरृतं नैरृतानां च नक्षत्रमभिपीड्यते मूलो मूलवता स्पृष्टो दूप्यते धूमकेतना सर्वं चैतद्विनाशाय राक्षसानाम् उपस्थितं काले कालगृहीतानां नक्षत्रं ग्रहपीडितं प्रसन्नाः सुरसाश्चापो वनानि पलवन्ति च प्रभान्त्यभ्यधिकं गन्धान् यथर्थो कुसुमाद्रुमाः व्यूढानि कपि सैन्यानि प्रकाशन्तेऽधिकं प्रभो देवानामिव सैन्यानि सङ्ग्रामे तारकामये एवमार्य समीक्षैतान् प्रीतो भवितुमर्हसि इति भ्रातरमाश्वास्य हृष्टः सौमित्रिरब्रवीत् अथावृत्य महीं कृत्स्नां जगाम महती च मूहुः ऋक्षवानरशार्दूलै नखदंष्ट्रायुधैर्वृतां कराग्रैश्चरणाग्रैश्च वानरैर्वृत्तितं रजः भीममन्तर्दधे लोकं निवार्य सवितुः प्रभां सपर्वतवनाकाशां दक्षिणां वरिवागिनी छादयन्ती ययौ भीमा द्यामिवाम्बुदसन्ततिः उत्तरन्त्यां च सेनायां सततं बहुयोजनं नदी स्रोतांसि सर्वाणि सस्यन्दुर्विपरीतवत् सरांसि विमलां भांसि द्रुमाकीर्णां च पर्वतान् समान् भूमिप्रदेशां च वनानि पलवन्ति च मध्ये न च सुमन्ताश्च तिर्यक्षादश्च वाविशत् समावृत्य महीं कृत्स्नां जगाम महती च मूहुः ते हृष्टमनसः सर्वे जग्मुर्मारुतरंहसः हरयो राघवस्यार्थे समारोपितविक्रमाः हर्षवीर्यबलोद्रेकान् दर्शयन्तः परस्परम् यौवनोत्सेकजान् दर्पान् विविधान् चक्रुरध्वनि तत्र केचिद्रुतं जग्मुम् उत्पेतुश्च तथा परे केचित् किलकिलां चक्रुर्वानरा वनगोचराः पास्फोटयञ्च पुच्छानि सन्निजग्नुः पदान्यपि भुजान् विक्षिप्य शैलां च द्रुमान् अन्ये बभञ्जिरे आरोहन्तश्च शृङ्गाणि
गिरीणां गिरिगोचराः महानादान् विमुञ्चन्ति त्वेलामन्ये प्रचक्रिरे ऊरुवेगैश्च ममृदुः लता जालान्यनेकशः जृम्भमाणाश्च विक्रान्तां विचक्रीडुः शिलाद्रुमैः शतैः शतसहस्रैश्च कोटिभिश्च सहस्रशः वानराणां सुघोराणां यूतैः परिवृता मही सा स्म याति दिवारात्रं महती हरिवाहिनी हृष्टा प्रमुदिता सेना सुग्रीवेणाभिरक्षितां वानरास्त्वरितं यान्ति सर्वे युद्धाभिनन्दिनः मुमोक्ष यशवः सीतां मुहूर्तं क्वापि नासता ततः पादपसंबाधं नानामृगसमायुतं सख्यपर्वतमासेदुं मलयं च महीधरं काननानि विचित्राणि नदे प्रस्रवणानि च पश्यन्नभिययौ रामः सख्यस्य मलयस्य च चम्पकास्तिलकां चूतान् अशोकान् सिन्धुवारकान् करवीरां च तिनिशान् भञ्जन्ते स्म प्लवङ्गमोहम् अङ्कोलां च करञ्जां च प्लक्षन्यग्रोदतिन्दुकान् जम्बूकामलकान् नीपान् भञ्जन्ति स्म प्लवङ्गमोहम् प्रस्थरेषु च रम्येषु विविधाः काननद्रुमोः वायुवेगप्रचलिताः पुष्पैरवकिरन्ति तान् मारुतः सुखसंस्पर्शो वातिचन्दनशीतलः षट्पदैर्जनुकूजद्भिर्वनेषु मधुगन्धिषो अधिकं शैलराजस्तो धातुभिः सुविभूषितः धातुभ्यः प्रसृतो रेणोर्वायुवेगविघट्टितः सुमहद्वानरानीकं छादयामास सर्वतः गिरिप्रस्थेषु रम्येषु सर्वतः सम्प्रपुष्पिताः केतक्यः सिन्धुवाराश्च वासन्त्यश्च मनोरमाः माधव्यो गन्धपूर्णाश्च कुन्दगुल्बाश्च पुष्पिताः चिरिबिल्वा मधुकाश्च मञ्जुला मुकुलास्तथां स्फूर्जकास्तिलकाश्चैव नागवृक्षाश्च पुष्पिताः चूताः पाटलयश्चैव कोविदाराश्च पुष्पिताः मुचलिन्दार्जुनाश्चैव शिंशुपाः कुटजास्तथां धवाः शाल्मलयश्चैव रक्ताः कुरुबक्कास्तथा हिन्तालास्तिनिशाश्चैव चूर्णका नीपकास्तथा नीलाशोकाश्च वर्णाम् अङ्कोलाः पद्मकास्तथा प्लवमानैः प्लवङ्गैस्तु सर्वैः पर्याकुलीकृताः व्याप्तस्तस्मिन् गिरौ शीताः पल्वलानि तथैव चाम् चक्रवाकानुचरिताः कारण्डवनिषेविताः प्लवैः क्रौञ्चैश्च सङ्कीर्णां वराहमृगसेविताः ऋक्षैस्तरक्षुभिः सिंहैः शार्दूलैर्भयावहैः व्यालैश्च बहुभिर्भीमैः सेव्यमानः समन्ततः पद्मैः सौगन्धिकैः पुल्लैः कुमुदैश्चोत्पलैस्तथा वारिजैर्विविधैः पुष्पैः रम्यास्तत्र जलाशयाः तस्य साधुषु कूजन्ते नानाद्विजगणास्तथा
स्नात्वा पीत्वोदकान्यत्र जले क्रीडन्ति वानराः अन्योन्यं प्लावयन्ति स्म शैलमारोह्य वानराः फलान्यमृतगन्धीनि मूलानि कुसुमानि च बभञ्जुर्वानरास्तत्र पादपानां मदोत्कटाः द्रोणमात्रप्रमाणानि लम्बमानानि वानराः ययोः पिबन्तो हृष्टास्ते मधूनि मधुपिङ्गलाः पादपानवभञ्जन्तो विकर्षन्तस्तथाः विधमन्तो गिरिवरान् प्रयोः प्लवगर्षभाः वृक्षेभ्योऽन्ये तु कपयो नर्दन्तो मधुदर्पिताः अन्यै वृक्षान् प्रपद्यन्ते प्रपतन्त्यपि चापरे बभूव स्वसुधातैस्तु सम्पूर्णा हर्यूतपैः यथा कमलकेदारैः पक्वैरिव वसुन्धरा महेन्द्रमथ सम्प्राप्य रामो राजीवलोचनः अद्यारोहन् महाबाहुः शिखरं द्रुमभूषितं ततः शिखरमारोह्य रामो दशरथात्मजः कूर्ममीनसमाकीर्णम् अपश्यत् सलिलाकरं ते सख्यं समतिक्रम्य मलयं च महागिरिम् आसेदुरानुपूर्व्येण समुद्रं भीमनिस्पनम् अवरुह्य जगामाशु वेलावनवनोत्तमम् रामो रमयतां श्रेष्ठः स सुग्रीवः स लक्ष्मणः अथ दौतोपलतलां तोयौघैः ससोत्थितैः वेलामासाद्य विपुलां रामो वचनमब्रवीत् एते वयमनुप्राप्ताः सुग्रीववरुणालयम् इहेदानीं विचिन्तासां यानः पूर्वं समुत्थिता अतः परमतीरोऽयं सागरः सरितां पतिः न चायमनुपायेन शक्यस्तरितुमर्णवः तदिहैव निवेशोऽस्तु मन्त्रः प्रस्तूयतामिति यथेदं वानरबलं परं पारमवाप्नुयात् इतीव स महाबाहुः सीताहरणकर्षितः रामः सागरमासाद्य वासमाज्ञापयत्तदा सर्वाः सेना निवेश्यन्तां वेलायां हरिपुङ्गवाम् सम्प्राप्तो मन्त्रकालो नः सागरस्यास्य लङ्घने स्वां स्वां सेनां समुत्सृज्य मा च कश्चित् कुतो व्रजेत् गच्छन्तु वानराः ज्ञेयं छन्नं भयञ्चनः रामस्य वचनं श्रुत्वा सुग्रीवः स लक्ष्मणः सेनां निवेशयत्तीरे सागरस्य द्रुमायते विरराजसमीपस्थं सागरस्य च तद्बलम् मधुपाण्डुजलक्षीमान् द्वितीय इव सागरः बेलावनमुपागम्य ततस्ते हरिपुङ्गवाः विनिविष्टाः परं पारं काङ्क्षमाणा महोदधेः तेषां निविशमानानां सैन्यसन्नाहवनीस्वनः अन्तर्धाय महानादम् अर्णवस्य प्रशुष्टुवे सा वानराणां ध्वजनी सुग्रीवेणाभिपालिता त्रिधा निविष्टा महती रामस्यार्थपराभवत् सा महार्णवमासाद्य हृष्टा वानरवाहिनी
वायुवेगसमाधूतं पश्यमाना महार्णवं दूरपारमसम्बाधं रक्षोगणनिषेवितं पश्यन्तो वरुणावासं विषेदुर्कर्यूथपाः चण्डनक्रग्रहं घोरं खपादो दिवसक्षये हसन्तमिव पेनौघैः नृत्यन्तमिव चोर्मिभिः चन्द्रोदयसमुद्धूतं प्रतिचन्द्रसमाकुलं पिनष्टीव तरङ्गाग्रैः अर्णवः पेनचन्दनं तदादाय करैरिन्दुर्लिम्पन्ति वादिगङ्गनाः चण्डानिलमहाग्राहैः कीर्णं तिमितिमिङ्गलैः दीप्तभोगैरिवाकीर्णं भुजङ्गैर्भुजगालयम् अवगाढं महासत्त्वैर्नानाशैलसमाकुलं सुदुर्गं दुर्गमार्गं तमगाधमसुरालयम् मकरैर्नागभोगैश्च विगाढवातलोलिताः उत्पेतुश्च निपेतुश्च प्रवृद्धा जलराशयः अग्निचूर्णमिवाविद्धं भास्वराम्बोर्महोरगं सुरारिविषयं घोरं पातालविषमं सदा सागरं चाम्बरप्रख्यमम्बरं सागरोपमं सागरं चाम्बरं चेति निर्विशेषमदृश्यत सम्पृक्तं नभसाप्यम्बः सम्पृक्तं च नभोऽम्बसां तादृग्रूपे स्मदिष्येते तारारत्नसमाकुले समुत्पतितमेघस्य वीचिमालाकुलस्य च विशेषो न द्वयोरासीत् सागरस्याम्बरस्य च अन्योन्यमाहताः सक्ताः सस्वनुर्भीमनिस्पनाः ऊर्मयः सिन्धुराजस्य महाभेर्यैवाहवे रत्नौघजलसन्नादं विषक्तमिव वायुनाम् उत्पतन्तमिव क्रुद्धं यादो गणगमाकुलं ददृशुस्ते महोत्साहा वाताहतमपां पतिम् अनिलोद्दतमाकाशे प्रवल्गन्तमिवोर्मिभिः ततो विस्मयमापन्ना ददृशुर्हरयोस्तदा भ्रान्तोर्मिजलसन्नादं प्रलोलमिव सागरम् ततो विस्मयमापन्ना ददृशुर्हरयस्तदा भ्रान्तोर्मिजलसन्नादं प्रलोलमिव सागरम् इति श्रीमद् रामायणे युद्धकाण्डे चतुर्थः सर्गः श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम्।